शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुमयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषी दयमुभयसाधारणतया स्थितः सम्बन्धो वा समरसपरानन्दपरयो मनस्त्वं व्योमत्वं मरुदसि मरुत्सारतिरसि त्वमापस्त्वं भूमिः परिणतायां न हि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारम् शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरम् परं शम्भुं वन्दे परिमिलितपाशं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि बालोकभुवने विशुद्धौ ते शुद्ध